सर्वेभ्यः सुप्रभातम्। कक्षाम् आरभामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्न बन्धाय साविद्याय विमुक्तये आयासाय परं कर्म विद्यान्यशिल्पनैपुणम् अनुवर्तयन्तु मात्र। श्री गुरुभ्यो नमः। प्रणामाः सर्वेभ्यः। ह्यः अस्माभिः किं चिन्तनं कृतम् इति चेत् यद्यपि लृतकशब्दः नास्ति तथापि रिफिड अनन्तरं रिफिड् इति शब्दद्वयं वर्तते। तर्हि तदर्थं वा किं कर्तव्यं भवति, लिकारोपदेशः कर्तव्यः भवति इति विचारः ह्यः अस्माभिः कृतः। परन्तु तत्रापि पुनः तैः उक्तं भवद्भिः प्रयोजनं तावत् अव्युत्पत्तिपक्षे उक्तम्। इदानीं परिहारस्तु व्युत्पत्तिपक्षे उच्यमानः अस्ति, इदं न युज्यते इति। तत्र इतः परं समाधानं वक्तव्यं वर्तते। तत् समाधानम् इतः परम् उच्यते। प्रत्याख्यानभाष्यम् इति अस्ति, नैषदोषः इति इतः परं पठनीयमस्ति। ह्यस्तनम् अवगतं खलु सर्वम्? आम् आचार्य, नमस्कारः आचार्य। हा, नमस्कारः। अग्रे पठन्ति वा इतः परं पङ्क्तिं? नैषदोषः इत्यतः पठनीयमस्ति। नैषदोषः कुत्र अस्ति? अधः अस्ति। आम्, किञ्चित् उपरि करोति वा आचार्य? नैषदोषः। आम्, प्रत्याख्यानभाष्यं नैषदोषः पक्षान्तरैः अपि परिहाराः भवन्ति। उपरि करोति वा किञ्चित्? मूले एका एव पङ्क्तिरस्ति, इतः परं तत्र प्रदीपः वर्तते। अत्र इदानीं किम् उच्यते इत्युक्ते, भवद्भिः किमुक्तं? पक्षान्तरेण उत्तरं किं परिहारः उच्यमानः वर्तते, प्रयोजनं तावत् पक्षान्तरे उक्तम् इति खलु। तथा अतः दोषः तत्र इति भवद्भिः उच्यमानं, परन्तु अत्र दोषः नास्ति। किमर्थम् इति चेत् बहुत्र पक्षान्तरे स्थित्वा आक्षेपः कृतः वर्तते, तस्य समाधानमपि अन्यस्मिन् पक्षे स्थित्वा दत्तं वर्तते। तादृशस्थानानि अपि सन्ति। अस्माभिः अ इ उम् इति सूत्रं पठितं वर्तते। यदि स्मर्यते तर्हि तत्र अ इ उण् इति यत् सूत्रं वर्तते तत्र व्यक्तिपक्षे आरब्धं तत् सूत्रम्। अर्थात् व्यक्तिपक्षे दोषादिकं सर्वं दर्शयित्वा तत्र चर्चादिकं सर्वमपि जातं, परन्तु अन्ततो गत्वा परिहारः कस्मिन् पक्षे दत्तः वर्तते अस्माभिः? तत्र जातिपक्षे। सम्यक् वा? तर्हि व्यक्तिपक्षे आरम्भः कृतः, परिहारः जातिपक्षे उक्तः, तर्हि अत्रापि पक्षान्तरे परिहारः अस्ति। सम्यक् वा? तर्हि पक्षान्तरे समाधानादिकं प्रयोजनादिकं सर्वम् उच्यते चेत् तस्य परिहारः पक्षान्तरेण न दातव्यः इति नास्ति कोऽपि नियमः इत्यर्थः। तस्मात् अत्र प्रकृतेऽपि न दोषः। प्रयोजनं यदृच्छाशब्दाः सन्ति इति कृत्वा उक्तम्। अधुना समाधानं तु यदृच्छाशब्दाः न सन्ति इति पक्षे दीयमानं, परन्तु तद् दोषाय तु न भवति इति अत्र इदानीं समाधानं दीयते। अवगतम्? आम् आचार्य। अग्रे प्रदीपं पठन्ति वा? पक्षान्तरैः एकनिमिषम्। आम्, पक्षान्तरैः अपि इति यथा द्रव्यपक्षे स्वरूपाणाम् इति इत्यस्य आरम्भः, जातिपक्षे तु प्रत्याख्यानम्, एवम् अस्य अपि इत्यर्थः। अव्युत्पन्नसंज्ञा शब्दपक्षे अपि परम्परयाताः प्रयुक्ताः एव संज्ञाः कर्तव्याः। इदानीं पश्यन्तु, स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रमस्ति। तत् सूत्रं कस्मिन् पक्षे अपेक्षितम्?
कस्मिन् पक्षे आरब्धम्? तत्र द्वितीया विभक्ति द्विवचनस्य कृते अस्ति स्वरूपाणाम् एकशेष एकविभक्ति यत्र राम रामौ इति राम राम सम्यक्, इति द्विवचनं वा बहुवचनं वा यत्र हा वर्तते तत्र एकार्थी भाव सम्यक् तत्र तत् सम्यक्, परन्तु मम प्रश्नः कः इत्युक्ते जातिपक्षे अपि अपेक्षितं वा अथवा व्यक्तिपक्षे केवलम् अलं वा? व्यक्तिपक्षे सम्यक् खलु, व्यक्तीनाम् आनन्त्यं वर्तते इति कृत्वा अनेके व्यक्तयः यदा प्राप्नुवन्ति तदा स्वरूपाणाम् एकः एव शिष्यते इति उच्यते तत्र। सत्यं? तर्हि स्वरूपाणाम् एकशेष एकविभक्तौ इति यत् सूत्रं तद् व्यक्तिपक्षे आरब्धं, परन्तु तस्य प्रत्याख्यानं क्रियते जातिपक्षे। तर्हि अत्रापि तथैव अस्ति। पक्षान्तरे आरब्धं, पक्षान्तरे तस्य परिहारः उच्यते, प्रत्याख्यानं पक्षान्तरे उच्यते। सम्यक् वा? तर्हि पक्षान्तरे स्थित्वा उत्तरं दातुं शक्यते, तत्र दोषः नास्ति इति अत्र इदानीं तैः दर्शितम्। सम्यक् वा? तर्हि इदानीम् अव्युत्पन्नशब्दाः संज्ञात्वेन नैव प्रयुज्यन्ते वा इति चेत् न। ये अव्युत्पन्नशब्दाः सन्ति ते संज्ञात्वेन प्रयुज्यन्ते, परन्तु कीदृशाः अव्युत्पन्नशब्दाः इति चेत् ये परम्परातः आगताः, शिष्टैः प्रयुक्ताः परम्परातः ये शब्दाः आगताः अव्युत्पन्नाः ते केवलं संज्ञात्वेन प्रयोक्तव्याः, तद्भिन्नाः संज्ञात्वेन प्रयोक्तुं न शक्यन्ते इत्यर्थः। अवगतं वा? तर्हि अयं यः लतकशब्दः सः तु परम्परातः न आगतः वर्तते, शिष्टप्रयुक्तः न, तस्मात् सः इदानीं संज्ञात्वेन विनियोक्तुं न शक्यते इति कृत्वा नास्ति, तदर्थं लिकारोपदेशः न कर्तव्यः इति सिद्ध्यति। सम्यक् वा? अवगतं खलु? अहमेकवारं पङ्क्तिं पठामि, पश्यन्तु। पक्षान्तरैरपि इति यथा द्रव्यपक्षे स्वरूपाणाम् इत्यस्य आरम्भः, जातिपक्षे तु प्रत्याख्यानम्, एवम् अस्यापि इत्यर्थः। अर्थात् प्रयोजनं यद्यपि अव्युत्पत्तिपक्षे उच्यते तथापि परिहारः तु व्यक्तिपक्षे भवितुमर्हति इत्याशयः। अव्युत्पन्नसंज्ञाशब्दपक्षेऽपि पारम्पर्यायाताः शिष्टप्रयुक्ताः एव संज्ञाः कर्तव्याः। अव्युत्पन्नशब्दाः यत्र संज्ञात्वेन प्रयुज्यन्ते तत्रापि किं कर्तव्यं? शिष्टप्रयुक्ताः ये परम्परातः आगताः शब्दाः सन्ति तेषामेव संज्ञायां विनियोगः कर्तव्यः। लितकशब्दः न तथा इति कृत्वा किं न भवति, तत्र तस्य संज्ञात्वेन विनियोगः भवितुं नार्हति। तस्मात् प्रथमं प्रयोजनं यदुक्तम् आसीत् लकारोपदेशस्य तद्वारितं भवति इदानीं। सम्यक् वा? अग्रे पठन्ति वा? द्वितीयं यत् प्रयोजनम् उक्तमासीत् अशक्तिजानुकरणार्थं लकारोपदेशः कर्तव्यः इति, तदितः परं तस्य प्रत्याख्यानं क्रियते। पठन्ति वा? द्वितीयप्रयोजनप्रत्याख्यानवार्तिकम्। द्वितीयप्रयोजनप्रत्याख्यानवार्तिकम् अनुकरणं शिष्ट अशिष्ट अप्रतिषिद्धेषु यथा लौकिकवैदिकेषु। भाष्यं पठामि अग्रे आचार्य? अनुकरणं हि शिष्टस्य साधु भवति, अशिष्ट अप्रतिषिद्धस्य वा नैव तत् दोषाय भवति न अभ्युदयाय, यथा लौकिकेषु वैदिकेषु च कृतान्तेषु। लोके तावत् यः एवम् असौ ददाति, यः एवम् असौ यजते, यः एवम् असौ अधीते इति तस्य अनुपूर्वं दद्यात् च यजेत् वा अधीयीत च सः अपि अभ्युदयेन युज्यते। वेदेऽपि यः एवं विश्वसृजः सत्राणि किमस्ति आचार्य? तत् सत्राणि अध्यासते इति तेषाम् अनुपूर्वं तद्वत् सत्राणि अध्यासीत सः अपि अभ्युदयेन युज्यते। अशिष्ट
अशिष्ट अप्रतिषिद्धम् यः एवमसौ हिक्कति यः आम् हिक्कति एवमसौ हसति यः एवमसौ कण्डूयति इति तस्य तस्य अनुपूर्वं हिकेञ्च हसेच्च कण्डूयेच्च नैव तत् उपायस्य अन्य किमस्ति उपायस्यात् नैव तद् दोषाय स्यात् नाभ्युदयाय। हा न अभ्युदयाय स्यात् न अभ्युदयाय यः तु एकनिमिषं खलु एवम् असौ ब्राह्मणं हन्ति एवमसौ सुरां पिबति इति तस्य अनुपूर्वं ब्राह्मणं हन्यात् सुरां वा पिबेत् सः अपि मन्ये पतितः स्यात्। सम्यक् पश्यन्तु इदानीम् अत्र किम् उच्यमानमस्ति इत्युक्ते अनुकरणविषये इतः परं द्वितीयं प्रयोजनमुक्तमासीत् अनुकरणस्थः लकारः वर्तते अतः तत्र कार्यार्थं लकारोपदेशः कर्तव्यः भवति इति उक्तमासीत् परन्तु इतः परम् एते किं वदन्ति इत्युक्ते कीदृशम् अनुकरणं साधु भवति कीदृशस्य अनुकरणस्य किञ्चित् प्रयोजनादिकं सर्वं नास्ति इति इदानीम् अत्र दर्शयन्तः सन्ति एते किं तैः उक्तम् अनुकरणं शिष्टाशिष्टप्रतिषिद्धेषु यथा लौकिकवैदिकेषु अनुकरणं यदस्ति तत् शिष्टस्य अनुकरणं क्रियते चेत् तदनुकरणं साधुर्भवति परन्तु यदि अशिष्टाप्रतिषिद्धस्य अनुकरणं क्रियते तर्हि तद् दोषाय अपि न भवति प्रयोजनाय अपि न भवति इत्यर्थः। सम्यक् वा पाठिकस्य अर्थः अवगतः वा अनुकरणं यत् क्रियमाणं तदनुकरणं यदि शिष्टस्य अनुकरणं तर्हि तदनुकरणं साधुर्भवति परन्तु यदि तदनुकरणम् अशिष्टाप्रतिषिद्धं तर्हि तद् साधुरपि न भवति अथवा तु तेन कोऽपि दोषः अपि नास्ति लोके तथैव व्यवहारः वर्तते इत्यर्थः। कथम् इति चेत् तत्र ते दृष्टान् यथा लौकिकेषु वैदिकेषु च कृतान्तेषु इति उक्तं लौकिकवैदिकसिद्धान्ताः ये सन्ति तत्रापि एवमेव वर्तते कथम् इति चेत् लोके तावदिति उदाहरणं दर्शयन्ति लोकस्य दृष्टान्तं दर्शयन्ति य एवमसौ ददाति य एवमसौ यजते य एवमसौ अधीते एकः वर्तते सः किं करोति ददाति दानं करोति एवमेव यागं वा करोति अथवा तु अध्ययनं वा करोति तर्हि तं दृष्ट्वा अपरः किं कुर्यात् दानं कुर्यात् अध्ययनं वा कुर्यात् अथवा तु यागं वा कुर्यात् तर्हि तादृशस्य कृते किं भवति यः अनुकरणं कुर्वन्नस्ति इदानीं तस्मै तस्य प्रयोजनम् अवश्यं प्राप्यते किमर्थमिति चेत् शिष्टस्य अनुकरणं कुर्वन्नस्ति सः इदानीम् इति कृत्वा अवगम्यमानं वा आचार्य तर्हि शिष्टेन यत् क्रियमाणं तद्यदि अनुक्रियते तर्हि अवश्यं तेन कर्मणा यत् फलं प्राप्तव्यं तदवश्यं प्राप्यते इत्यर्थः एवमेव वेदेपि विश्वसृजिति एकः यागः वर्तते सः यागः कर्तव्यः इति उक्तं तर्हि तस्य अनुकरणं यः इदानीं करोति वेदे उक्तम् इति कृत्वा यः तदाचरति तस्य अवश्यं फलं प्राप्यते सम्यक् वा तर्हि य एवं विश्वसृजः सत्राण्यध्यासते इति तेषाम् अनुकुर्वन् तद्वत् सत्राणि अध्यासीत सः अपि अभ्युदयेन युज्यते वेदे उक्तत्वात् यदि तत् कर्म क्रियते तर्हि अवश्यं तेन फलप्राप्तिः भविष्यति एव अभ्युदयः भवत्येव इत्याशयः अवगतम् इदं द्वयं लौकिकम् उदाहरणं वैदिकम् उदाहरणं च आचार्य शिष्टस्य यदनुकरणं वर्तते तत् साधुः भवति इति इदानीं दर्शितम् अशिष्टाप्रतिषिद्धं यत् कर्म वर्तते यथा हिक्कति इत्युक्ते हिच्की इत्यर्थः एवमेव हासः वा कण्डूयनं वा इति एतादृशं कर्म यद् अशिष्टाप्रतिषिद्धं कर्म तत् कुत्रापि न प्रतिषिद्धं परन्तु तद् अशिष्टं कर्म तर्हि अशिष्टाप्रतिषिद्धं यत् कर्म वर्तते तदिदानीं कश्चन एकः किं कुर्वन्नस्ति हासं कुर्वन्नस्ति तर्हि तस्य अनुकरणं यदि इदानीं मया क्रियते तर्हि मह्यं किमपि दोषः अपि नास्ति प्रयोजनमपि नास्ति इत्यर्थः सम्यक् परन्तु यत् प्रतिषिद्धं कर्म तादृशं प्रतिषिद्धं कर्म क्रियते चेत् अवश्यं तेन
किं भवति नरकप्राप्तिः भविष्यति इति अग्रिम एतस्मिन् दर्शयन्ति। यस्तु खल्वेवमसौ ब्राह्मणं हन्ति ब्राह्मणहननं न कर्तव्यम् इति निषिद्धं कर्म वर्तते। ब्राह्मणहननरूपं यत् कर्म तद् निषिद्धं कर्म, ब्राह्मणहननं न कर्तव्यम् इति निषेधः वर्तते। एवमेव सुरापानं न कर्तव्यम् इति सुरापानस्यापि निषेधः वर्तते। तर्हि यद् निषिद्धं कर्म तद्यदि क्रियते, निषिद्धं कर्म इदानीम् एकः किं करोति, ब्राह्मणहननं करोति, तं दृष्ट्वा अपरः यदि तस्य अनुकरणं कुर्यात्, ब्राह्मणहननं कुर्यात्, तर्हि तस्यापि नरकप्राप्तिः अवश्यं भवति। अतः तदेव उच्यते यस्तु खल्व एवमसौ ब्राह्मणं हन्ति एवमसौ सुरां पिबति इति तस्यानुकुर्वन् ब्राह्मणं हन्यात् सुरां वा पिबेत् सोऽपि मन्ये पतितः स्यात्। मन्ये इत्युक्ते नरके पतितः स्यात् इत्यर्थः। स्पष्टम्? आम् आम् स्पष्टम्। आचार्य। तर्हि इदानीम् अत्र किं प्रतिपादितम् इति चेत् यद् शिष्टस्य अनुकरणं तद् यदि क्रियते तर्हि तद् साधुः भवति, यद् अशिष्टा प्रतिषिद्धं कर्म तस्य अनुकरणं यदि क्रियते तर्हि तद् दोषाय अपि न भवति, अभ्युदयाय अपि न भवति। यत्तु प्रतिषिद्धं कर्म वर्तते तस्य अनुकरणं यदि क्रियते तर्हि अवश्यं तेन दोषः भवति इति एतावत्पर्यन्तम् इदानीम् अत्र प्रतिपादितम्। अग्रे प्रदीपं पठन्ति वा? हरि ओं, श्रूयते खलु? आं श्रूयते आम् आचार्य। अग्रे नयति। भगिनी प्रयो पठति वा? आं पठतु। आमाम् प्रयोजनसामर्थ्यभाष्यं विषमः उपन्यासः। यश्चैवं हसन्ति यश्चानुहन्ति उभौ तौ हतः। यश्चापि पिबति यश्चानुपिबति उभौ तौ पिबतः। यस्तु खलु एवमसौ ब्राह्मणं हन्ति एवमसौ सुरां पिबति इति तस्य अनुकुर्वन् स्नातानुलिप्तः माल्यगुणकण्ठः कदलीस्तम्भं छिन्द्यात् पयो वा पिबेत् न स मन्ये पतितः स्यात्। तस्मात् प्राक् तत्र प्रदीपः त्यक्तः अस्ति। प्रयोजनान्तरमपि वार्तिककारः प्रत्याचष्टे इति वर्तते। क्षम्यतां पठामि तत्। हा हा। प्रयोजनान्तरमपि वार्तिककारः प्रत्याचष्टे अनुकरणमिति अनुकार्यस्य दुष्टत्वाद् अनुकरणे अपि दुष्टत्वं मन्यन्ते सुरापानानुकरणवत्। तर्हि इदानीं प्रयोजनान्तरं द्वितीयं प्रयोजनं यदुक्तमासीत् तदपि निराकरोति वार्तिककारः इत्यर्थः, अनुकरणम् इति वार्तिकेन। इदानीं पश्यन्तु, तैः तत्र किं प्रतिपादितम् इत्युक्ते यदि अनुकार्यं दुष्टं, अनुकार्यं यदि दुष्टं तर्हि तदनुकरणमपि दुष्टं भवति। यथा सुरापानं तथा। सुरापानम् इदानीं कश्चन करोति, तद्दृष्ट्वा यदि अहं तदनुकरणं करोमि चेत् तत्र यदनुकार्यं सुरापानं तद्दुष्टमस्ति इति कृत्वा अनुकरणमपि दुष्टम् इति इदानीं सः तत्र इदानीं चिन्तयति वार्तिककारः। सम्यक् वा? अनुकार्यस्य दुष्टत्वात् अनुकरणमपि दुष्टम् इति चिन्तयित्वा इदानीं सः इदं वदन् अस्ति इत्यर्थः। स्पष्टम्? अतः तत्तदेव लिख्यते अनुकार्यस्य दुष्टत्वात् अनुकरणे अपि दुष्टत्वं मन्यते सुरापानानुकरणवत्। यथा सुरापानानुकरणं दुष्टं तथा इत्यर्थः। स्पष्टम् इति भावयामि। अवगतं खलु? आम् आचार्य। अत्र सुरापान अनुकरणवत् इति अस्ति। सुरापानम् इति भवेत् वा सुरापानम् इति भवेत् वा? तत्र ममापि संशयः अस्ति, अहं तदवलोक्य वदामि। यतः अत्र आम् प्रदीपे तथा उक्तमस्ति परन्तु भाष्ये तु तथा प्रयोगः न कृतः, अतः सः एवं प्रयोगः चिन्त्यः तदहं अस्तु स्पष्टं करोमि। धन्यवादः। इतः परम् अग्रे नास्ति। भवद्भिः इदानीं दृष्टान्तः दर्श्यमानः वर्तते। कुत्र? अनुकरणं यदि अनुकार्यं दुष्टं तर्हि अनुकरणमपि दुष्टं भवति इति भवद्भिः इदानीं प्रदर्शितं। सम्यक् वा? परन्तु सः दृष्टान्तः इदानीम् अत्र प्रकृते न युज्यते। किमर्थम् इति चेत् पश्यन्तु, यदि कश्चित् हन्ति तस्य अनुकरणं कुर्वन् अपरः यदि हननं कुर्यात् तर्हि उभौ अपि तौ हतः इत्यर्थः।
सत्यं खलु? हा, एवमेव यदि कश्चित् सुरां पिबति तस्य अनुकरणं कुर्वन् यदि कश्चित् सुरां पिबेत तर्हि तौ उभौ अपि पिबतः इत्यर्थः, सुरां पिबतः इत्यर्थः। सत्यं खलु? एवम् परन्तु कश्चित् ब्राह्मणहननं करोति, कश्चित् किं करोति, ब्राह्मणं हन्ति, तस्यानुकरणं कुर्वन् अपरः किं कुर्यात्, कदाचित् कदलीस्तम्भं छिन्द्यात्। किं पश्यन्तु, भेदः अस्ति। यदि एकः ब्राह्मणहननं करोति तर्हि तद्दृष्ट्वा अपरः तस्य अनुकरणं कुर्वन् किं कुर्यात्, कदलीस्तम्भं छिन्द्यात्। एवमेव यदि कश्चित् सुरां पिबति तर्हि तस्य अनुकरणं कुर्वन् अपरः किं कुर्यात्, पयः पिबेत्, तदनुकरणं कुर्वन् पयः पिबेत्। तर्हि किं यः इदानीम् अनुकरणं कुर्वन् अस्ति सः अपि पापभाग् भवति वा? न अवगतं वा? अवगतम्। एकवारं वदति किं पुनश्च? पश्यन्तु, एकः वर्तते, इदानीं सः ब्राह्मणहननं कुर्वन् अस्ति, सम्यक् वा? तर्हि तं दृष्ट्वा अपरः तस्य अनुकरणं करोति। किं करोति सः इति चेत्, प्रथमः यः अस्ति सः ब्राह्मणहननं करोति, परन्तु तं दृष्ट्वा यः अनुकरणं करोति सः किं करोति, कदलीस्तम्भस्य हननं करोति, न तु ब्राह्मणस्य। एवमेव एकः यदि सुरापानं करोति तर्हि तं दृष्ट्वा अपरः किं करोति, तस्य अनुकरणं कुर्वन् पयः पिबति, न तु सुराम्। तर्हि इदानीं यं दृष्ट्वा अनुकरणं कृतं वर्तते, अर्थात् येन अनुकरणं क्रियमाणं सः अपि इदानीं पापभाग् भवति वा इति मम प्रश्नः। न भवति। किमर्थं न भवति? आम् इति मम आशयः। भवति सः चेत् किमर्थं ब्राह्मणहननं भवति? न करोति। किं किं? सः ब्राह्मणहननं न करोति, हा, सुरामपि न पिबति। सम्यक्, परन्तु तैः तु उक्तं खलु, किमुक्तं, यदनुकरणं क्रियते, एतावत्पर्यन्तं आमाम्। तैः किं प्रतिपादितम्, अनुकरणं क्रियमाणं चेत् तद् दोषाय अनुकरणम् भवति इति खलु। एवम्। परन्तु भवत्या यदुक्तं तत् सत्यमेव अस्ति। तदेव अग्रे उत्तर समाधानत्वेन पठ्यते। अत्र इदानीं पश्यन्तु, अहमेकवारं पङ्क्तिं पठामि। विषमः उपन्यासः, यश्चैवं हन्ति यश्च अनुहन्ति उभौ तौ हतः, यश्चापि पिबति यश्च अनुपिबति उभौ तौ पिबतः। एतावत् स्पष्टम्? आम् आम्। अग्रे, यस्तु खल्वेवमसौ ब्राह्मणं हन्ति एवमसौ सुरां पिबतीति तस्यानुकुर्वन् स्नातानुलिप्तः माल्यगुणकण्ठः कदलीस्तम्भं छिन्द्यात् पयो वा पिबेत्। तत्र विशेषणद्वयं दत्तं वर्तते, स्नातानुलिप्तः पुनश्च माल्यगुणकण्ठः इति। स्नातानुलिप्तः इत्यस्य आशयः कः वर्तते इति चेत्, स्वस्थचित्तः यः वर्तते, विवेकी यः वर्तते सः इत्यर्थः। स्नातानुलिप्तः इत्युक्ते स्वस्थचित्तः इत्यर्थः। यः स्वस्थचित्तः सः कदापि दुष्टं कार्यं न करोति। अकार्यं दुष्टं कार्यं तावत् अस्वस्थचित्तः यः सः एव कुर्यात्, सम्यक् वा? परन्तु स्नातानुलिप्तः किं करोति इत्युक्ते कदापि दुष्टं कार्यं न करोति। एवमेव इतोपि एकं विशेषणं दत्तं, माल्यगुणकण्ठः। माल्यगुणकण्ठः इत्यस्य आशयः अयं वर्तते, प्रशंसयितुं योग्यः यः, जनानां मध्ये यः प्रशंसयितुं योग्यः तादृशः, अर्थात् विवेकी इत्यर्थः अन्ततो गत्वा। तर्हि यः स्नातानुलिप्तः माल्यगुणकण्ठः सः कदापि दुष्टं कार्यं न करोति। तर्हि सः अनुकरणकरणसमये किं करोति, कदलीस्तम्भस्य हननं करोति, पुनश्च पयः पिबति, सम्यक् वा? तर्हि परन्तु तस्य तु नरकप्राप्तिः नास्ति तादृशस्य तु, सत्यं खलु? आचार्ये, हा, किन्तु कदलीस्तम्भस्य हननम् अपि तु एकः दोषः नास्ति वा? इति कुत्रापि न प्रतिषिद्धं खलु तत् कर्म। परन्तु यथा
ब्राह्मणः न कर्तव्यम् इति वेदे यथा निषेधः उक्तः तथा अस्य विषये तु निषेधः नास्ति खलु। किन्तु किन्तु कस्यापि हननं तु दोषाय एव न वा? अस्माकं दृष्ट्या सर्वं दोषाय भवति। हा, यथा वयम् इदानीं चिन्तयामः तथा कदलीस्तम्भः कर्त्यते चेदपि तद् दोषाय इति, परन्तु अत्र इदानीं किं तस्य आशयः कः भवति इत्युक्ते सः ज्ञापयितुम् इच्छेत्, यः पुरतः ब्राह्मणहननं करोति तं ज्ञापयितुम् इच्छेत् किमिति, ब्राह्मणहननं न कर्तव्यम्, अतः सः कदाचित् एवं कुर्यात्। अस्तु सम्यक् वा? आचार्य। अतः तद् दोषाय अपि न भवति। यथा ब्राह्मणहननेन नरकप्राप्तिः भवति इति उक्तं तथा छेदनेन पापं भवति इति तु न उच्यते कुत्रापि। न उच्यते इति कृत्वा कर्तव्यमिति तत्र मम तात्पर्यं न उक्तमिति कृत्वा तद् कर्तव्यमेव इति न, परन्तु अत्र इदानीं यद्यपि क्रियते चेदपि दोषस्तु नास्ति इति इत्यत्र तात्पर्यम्। सम्यक् वा? तर्हि भवद्भिः पूर्वं यदुक्तं किमिति, अनुकरणस्य दुष्टत्वात् अनुकार्यम् क्षम्यताम्, अनुकार्यस्य दुष्टत्वात् अनुकरणमपि दुष्टं भवति इति भवद्भिः यदुक्तं तद् विरुद्धमस्ति, इदानीं तथा वक्तुं न शक्यते इति इदानीं प्रतिपादितम्। स्पष्टम्? आचार्य। हा, प्रदीपस्य पङ्क्तिं पठन्ति वा? भाष्यकारस्तु अनुकरणार्थत्वं समर्थ्यते विषमः इति न हि अनुकार्यस्य दोषेण अनुकरणस्य दुष्टत्वं विहितकरणाद्धि धर्मोत्पत्तिः प्रतिषिद्ध आचरणात् च अधर्मः भवति, न तु अनुमानेन धर्माधर्मयोः व्यवस्थेति मन्यते। सुरापानादौ तु तस्याः एव क्रियायाः अनुष्ठानात् सादृश्य अभावात् किमस्ति नास्ति अनुकरणत्वं। नास्ति अनुकरणत्वं दानादीनां स्मार्तत्वात् किमस्ति एतत् स्मार्तत्वात् लौकिकत्वम् उच्यते। लौकिकत्वम् उच्यते। इदानीं पश्यन्तु, अत्र किम् उच्यमानमस्ति इत्युक्ते भाष्यकारः किं वदन् अस्ति इति चेत् अनुकरणार्थत्वं समर्थयति इति तत्र आरब्धं विषमः उपन्यासः इति। अनुकरणं भवितुमर्हति प्रकृते इति सः इदानीं साधयितुं गच्छति। किमर्थम् इत्युक्ते अनुकार्यं यदि दुष्टं, अनुकार्यस्य दुष्टत्वात् अनुकरणस्यापि दुष्टत्वं भवति इति वक्तुं न शक्यते इत्यर्थः। तदेव इदानीं तत्र प्रतिपादितं भाष्यकारैः। सम्यक् वा? पश्यन्तु, धर्माधर्मयोः उत्पत्तिः कथम् इति चेत् यद् वेदविहितं कर्म, वेद वा अथवा तु स्मार्तविहितं यत् कर्म, विहितकर्मकरणेन धर्मोत्पत्तिः अवश्यं भवति, प्रतिषिद्धं यत् कर्म वर्तते तदाचरणेन अधर्मोत्पत्तिः भविष्यति इत्यर्थः। तत्र अनुमानेन धर्माधर्मयोः व्यवस्था न क्रियते। यदि किं क्रियेत, यदि विहितं कर्म क्रियेत तर्हि तेन धर्मोत्पत्तिः स्यात् इति अनुमानादिकं किमपि नास्ति तत्र, अपि तु निश्चयः एव वर्तते। यदि विहितं कर्म क्रियते तर्हि अवश्यं तेन धर्मोत्पत्तिः भवति, यदि तु प्रतिषिद्धं कर्म आचर्यते तर्हि अवश्यं तेन अधर्मोत्पत्तिः भवति इति धर्माधर्मयोः किमस्ति, अनुमानेन व्यवस्था न क्रियते, अपि तु निश्चयः तत्र वर्तते इत्यर्थः। अतः तदेव उच्यते विहितकरणाद्धि धर्मोत्पत्तिः प्रतिषिद्धाचरणाच्च अधर्मो भवति, न तु अनुमानेन धर्माधर्मयोः व्यवस्था इति मन्यते इत्यर्थः। स्पष्टमेतावत्? अग्रे इदानीं पश्यन्तु, अग्रिमपङ्क्तिः लिखिता अस्ति सुरापानादौ तु तस्याः एव क्रियायाः अनुष्ठानात् सादृश्याभावात् नास्त्यनुकरणत्वम्। भवद्भिः इदानीम् अत्र यद् दर्श्यमानं वर्तते, कदलीस्तम्भं वा हन्यात् सुरां वा पयः वा बिभेत् इति, तत्र
पश्यन्तु सुरापानरूप यद्यपि पानरूपा क्रिया समाना सुरापानं येन क्रियमाणं पुनश्च येन पयः पीयमानः तत्र उभयत्रापि पानं समानं पानरूपक्रिया समाना तथापि पानरूपक्रियायाः एव उभयत्रापि अनुष्ठानं वर्तते तथापि क्रियायां सादृश्यं वर्तते वा पानरूपक्रिया नास्ति समाना उभयत्रापि परन्तु पानरूपक्रियायां सादृश्यमस्ति वा नास्ति पानरूपक्रियायाः तु अस्ति किल क्रियायाः सादृश्यमस्ति पानम् इति या क्रिया सा क्रिया उभयत्रापि समाना परन्तु तत्र क्रियायां सादृश्यं वर्तते वा क्रियायां द्रव्यं नास्ति समानमस्ति वा नास्ति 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 खलु किमर्थम् इत्युक्ते एकत्र सुरा पीयमाना अस्ति अपरत्र पयः पीयमानः पयः पीयमानं क्षम्यताम् सत्यं खलु उभयत्रापि पानरूपक्रिया सत्यमनुष्ठीयमाना उभयत्रापि पानं क्रियमाणं परन्तु पानक्रियायां सादृश्यं नास्ति यतः एकत्र किं क्रियमाणमस्ति सुरा पीयमाना वर्तते इतोपि अपरत्र पयः पीयमानः तर्हि यद्यपि क्रिया समाना चेदपि क्रियायां सादृश्यं तु नास्ति तर्हि सादृश्यं नास्ति इति कृत्वा अत्र अनुकरणमेव भवितुं नार्हति अनुकरणं तदा एव भवति यदा यथा तत्र क्रियमाणं तथैव यदि अत्र आचर्यते तर्हि तद् अनुकरणं भवति परन्तु अत्र तु द्रव्यभेदः वर्तते इति कृत्वा अत्र अनुकरणम् इति वक्तुं न शक्नुमः इत्यर्थः स्पष्टम् स्पष्टम् आचार्य तु सुरापानादौ तु तस्याः एव क्रियायाः अनुष्ठानात् क्रिया समाना पानरूपक्रियायाः एव अनुष्ठानं क्रियमाणं परन्तु क्रियायाः अनुष्ठानात् सादृश्याभावात् सादृश्यं नास्ति तत्र सादृश्याभावात् नास्ति अनुकरणत्वम् इति उक्तम् तत्र पूर्वं दानादि सर्वमपि तत्र लौकिक उदाहरणे स्वीकृतं वर्तते दानादीनां लौकिकत्वेन कथं तैः परिग्रहः कृतः इति चेत् दानादिकर्म यद्वर्तते तद् स्मार्तं कर्म स्मृति उक्तं कर्म इति कृत्वा तस्य लौकिकत्वम् उक्तं तत्र सम्यक् अग्रे पठन्ति वा आचार्य अग्रिमं पठित्वा समापयन्ति वा स्नातालु स्नातानुलिप्तः इति स्वस्थचित्तत्वं दर्शयति अस्वस्थेन हि चित्तेन अकार्यं क्रियते माल्यगुणकण्ठ इति लोकमध्ये प्रकाशते इत्यर्थः अकार्यं हि अप्रकाशं क्रियते लुतकशब्दः अपि यदा लुतकार्थे प्रयुज्यते तदा अपशब्दः यदा अनुकार्यं प्रत्याययति तदा साधुरेव अर्थभेदात् अस्वगोण्यादिवत् अस्वगुण्यादिवत् इदानीं पश्यन्तु तत्र स्नातानुलिप्तः माल्यगुणकण्ठः इति विशेषणद्वयं यद्दत्तं तत् किमर्थमिति वदन्ति स्नातानुलिप्तः इत्युक्ते तेन विशेषणेन स्वस्थचित्तत्वं दर्श्यमानमस्ति यः स्वस्थचित्तः सः कदापि अकार्यं न करोति यः अस्वस्थचित्तः सः एव अकार्यं करोति इत्यर्थः एवं माल्यगुणकण्ठः इत्यनेन लोकमध्ये लोकः इति अत्र जनाः विवक्षिताः तर्हि लोकमध्ये यः प्रकाशते जनानां मध्ये यः प्रकाशते सः अपि तादृशं कार्यं न करोति अकार्यं हि अप्रकाशं क्रियते यद् अकार्यं तद् सर्वेपि जनाः यथा न पश्येयुः तथा क्रियते यत्तु समीचीनं कार्यं तत् तथा वयं न कुर्मः सर्वेषां पुरतः एव तत् कार्यं क्रियते इत्यर्थः तर्हि अकार्यं हि अप्रकाशं क्रियते इति उच्यते तत्र अग्रे एवम् अग्रे वदन्ति लितकशब्दः अपि यदा लतकार्थे प्रयुज्यते तदा अपशब्दः यदि लितकशब्दस्य लितकार्थे प्रयोगः भवति तर्हि सः अपशब्दः भवति परन्तु यदा तु अनुकार्यं ज्ञापयितुं प्रयुज्यते तदा सः अपशब्दः न इदानीं कयाचित् लुतक इति उक्तं तर्हि तद् ज्ञापयितुं यदि मया पुनः लुतक इति शब्दः प्रयुज्यते तर्हि तदा सः अपशब्दः भवितुं नार्हति यतः मया इदानीं तं शब्दं ज्ञापयितुं सः शब्दः प्रयुज्यमानः वर्तते इति कृत्वा परन्तु यदि अहं लुतक इत्यर्थेव लुतकशब्दस्य प्रयोगं करोमि तर्हि सः अवश्यं दुष्टः शब्दः किमर्थमित्युक्ते तयोः अर्थभेदः वर्तते इति कृत्वा यदि लितकशब्दः इत्यर्थेव लितकशब्दः प्रयुज्यते तर्हि सः लितकार्थेव प्रयुक्तः परन्तु यदि अनुकरणं ज्ञापयितुम् अहं तस्य शब्दस्य प्रयोगं करोमि तर्हि तदा केवलं सः शब्दस्वरूपं बोधयितुं प्रयुक्तः तावदेव
तर्हि उभयोरपि अर्थभेदः वर्तते। यथा तत्र अश्व इति शब्दः वर्तते, सः यदि अश्व इत्यर्थे प्रयुज्यते तर्हि किं भवति? सः अपशब्दः भवति। एवमेव गोणी इति शब्दः यदि मया गौः इत्यर्थे प्रयुज्यते तर्हि सः अपशब्दः भवति, परन्तु गोणी इति वस्तुतः तस्य स्यूतम् इत्यर्थः यः वर्तते तदर्थे यदि प्रयोगः क्रियते तर्हि सः अपशब्दः न भवति, सः साधुशब्दः एव भवति। सम्यक् वा? आम् आचार्य। तर्हि एवम् इदानीं प्रकृतेऽपि भवद्भिः अनुकरणस्य दुष्टत्वात् अनुकार्यमपि दुष्टम् इति वक्तुं न शक्यते इति इदानीम् एतावत्पर्यन्तं प्रतिपादितम्। एतावत् भवतु, अग्रिमं श्वः अनुवर्तयामः। श्वः कक्षा अस्ति वा? सन्देशं स्थापयामः ग्रूप् मध्ये, अस्तु वा? आम्। हम्म? आचार्ये, तर्हि आम्। अर्थबोधाय अनुकरणं कृतं चेत् न दोषः, किन्तु तस्य स्थाने तस्य दोषपूर्णशब्दं कुर्मः तस्य अर्थस्य स्थाने, स्वार्थस्य स्थाने, तदा दोषः। एवं अनुकार्यं यद् अवगतम्। वर्तते, अनुकार्यं यद् भवति तद् अनुकार्यं केवलं ज्ञापयितुं मया इदानीं प्रयुज्यते चेत् तत्र इदानीं शब्दस्वरूपं ज्ञापयितुं प्रयोगः क्रियमाणः, अर्थं ज्ञापयितुं मम तत्र विवक्षा नास्ति, तर्हि तदा तत् साधुः भवति, तद् दोषाय न भवति। आम् परन्तु अर्थं ज्ञापयितुं यदि आचार्य, प्रयुज्यते अवगतम्। तर्हि दोषाय। आम् अवगतम् आचार्य। धन्यवादः आचार्य, स्पष्टम्। हा। आचार्य, समापयामः वा? आम्। अस्तु, प्रायः सर्वेभ्यः अवगतः इति भावयामः। अधुना समापयामहे। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतो तत्कर्म यन्न बन्धाय सा विद्याया विमुक्तये आयासाय परं कर्म विद्यान्या शिल्पनैपुणम्।